आदित्याय सोमाय मङ्गलाय बुधाय च गुरुशुक्रशनिभ्यश्च राहवेकेतवे नमः सूर्यग्रहश्लोकं जपाकुसुमसङ्काशं काश्यपेयं महाद्युतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं चन्द्रग्रहश्लोकम् दधि शङ्खतुषाराभं क्षीरो दधिसमुद्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं कुजग्रहश्लोकं धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं तं मङ्गलं बुधग्रहश्लोकम् प्रियङ्गुकलिकाश्यामं रूपेणाप्रतिमं बुधम् सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहं गुरुग्रहश्लोकं देवानां च ऋषीणां च गुरुं काञ्चनसन्निभं बुद्धिमन्तं त्रिलोकेशं तं नमामि बृहस्पतिं शुक्रग्रहश्लोकम् हिमकुन्दमृणालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम् शनैश्चरश्लोकम् नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्ताण्डसम्भूतं तं नमामि शनैश्चरम् राहुग्रहश्लोकम् अर्धकायं महावीरं चन्द्रादित्यभिमर्दनं सिंहिकागर्भसम्भूतं तं राहुं प्रणमाम्यहम् एतुग्रहश्लोकं पलाशपुष्पसङ्काशं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम्